चिन्नावधेस्य पूर्तिनावधेस्य तांसुतस्य अवजः धैर्य वीर्य विजय अभय आयुः आरोग्यार्थं मम इह जन्मनि जन्मान्तरेषु अवस्थान त्रयेषु च मनो अज्ञानस्य समस्त पाप निवृत्त्यर्थं मम सर्वाभीष्ट सिद्ध्यर्थं श्री वैखानस भगवतु शास्त्र प्रमाणेन देवस्य देव्योः वैवाहिक उत्सव सकल कर्मणि आचार्य मुखेन सत्तागम सुरगम सुशर्मा श्रीरामस्तु गुणाकरोधरक श्रीवत्
10 నిమిషాలు. సార్ ఒక్క నిమిషం ఓకే అందరు రండి